तदानीं भारतदेशः आत्मनिर्भरः आसीत्, धनधान्यम् आसीत्, परस्परं सौहार्दभावः आसीत्, सर्वेपि ऐश्वर्यशालिनः आसन्। अयं देशः वैभवपूर्णः आसीत्, अतः स्वर्णचटका इति नाम्ना व्यवह्रियते स्म। किं पुनः स्वर्णचटका भवितुम् अर्हति? विचार्यताम्। किं वा पुनः आत्मनिर्भरो भवितुम् अर्हति? सर्वैः अस्मिन् विषये विचारः करणीयः। गभीरः विषयः, अस्माभिः अस्मिन् क्षेत्रे कार्यं करणीयम्। युक्तं निश्चयेन कुर्मः। वार्तालापेन किमपि न भविष्यति, आदौ पठनीयं तदनन्तरं करणीयम्। यत्र लिखितम् अस्ति भारतं स्वर्णचटका आसीत्। षडर्तु समुपेतं भौगोलिक विविधता सम्पन्नं जैव वैविध्य पूर्णं च समग्र धरायाः पोषकमेतद् भारतं। दर्शनानि च विलोक्य भारतं विश्वगुरुत्वेन सम्पूजयन्ति सर्वे देशाः। सा प्रथमा संस्कृतिर्विश्ववारा। अवगतम्? अवगतम्। आश्चर्यं, पुराकाले एवं भवति स्म। सत्यं, किम् एवं शक्यते वा? अस्मिन् विषये विचारः करणीयः। गतदिनात् बुद्धेः दौर्भाग्यं किमपि न स्फुरति। मित्र, एका युक्तिः अस्ति। का युक्तिः अस्ति मित्र? पुराकाले जनाः पदभ्यां गच्छन्ति स्म। गच्छन्ति स्म? आत्मनिर्भराः भवन्ति स्म। भवन्ति स्म? इदानीं यानेन गच्छन्ति, अतः याने निर्भराः। आम्। तर्हि यानस्य चक्रमस्ति खलु? आम्। तस्य वायुं निष्कासयामः। तर्हि यानं न चलिष्यति, जनाः पदभ्यां गमिष्यन्ति, आत्मनिर्भरः भविष्यन्ति। तर्हि तु मम पार्श्वे अपि एका युक्तिः अस्ति। का उक्ति? दूरवाणी अस्ति, सर्वे तत्र लग्नः, दूरवाणीं चोरयामः, नद्यां क्षिपामः। उन्मत्ताः, किमर्थं व्यर्थवार्तालापं कुर्वन्ति? मम पार्श्वे एका युक्तिः अस्ति, सा एव उत्तमा, ताम् एव अनुसरामः। आगच्छन्तु मया सह। सर्वेषां स्वागतम्। अद्य प्राचीनभारतं स्मरामः। तदानीं भारतं स्वर्णचटका आसीत्, धनधान्यम् ऐश्वर्यम् अत्र सर्वम् आसीत्। किन्तु अद्य कोटिशः जनाः बुभुक्षिताः दीनहीनाश्च वर्तन्ते। अस्य कारणम् अस्ति विदेशात् वस्तूनि अत्र आगच्छन्ति, वयं क्रयणं कुर्मः, धनं विदेशं गच्छति, यथा ग्रामाध्यक्षमहोदयस्य आपणः। अत्र विदेशात् वस्त्राणि आगच्छन्ति, वयं स्वीकुर्मः, तेन अस्माकं धनं विदेशं गच्छति, अतः अस्माभिः आत्मनिर्भर ग्रामस्य निर्माणं करणीयं, यत्र ग्रामे एव सर्वेषां वस्तूनां निर्माणं भविष्यति, तेन अस्माकं देशः पुनः आत्मनिर्भरः भविष्यति। हरि ओम्। राधे राधे, कथं सन्ति सर्वे? राधे राधे। किं कुर्वन्ति? वस्त्रं शिक्षामि। किं प्रचलति? भवतु भवतु, आत्मनिर्भरः। ग्रामः ग्रामः, आत्मनिर्भरः। नगरं नगरं, आत्मनिर्भरः। क्षेत्रं क्षेत्रं,
आत्मनिर्भरम् भवतु भवतु आत्मनिर्भरम् एतेषां किमपि करणीयं निश्चयेन कुर्मः प्रधाना अत्र किं करोति भवतु मया किं करणीयम् अहं चलामि स्वमार्गे अस्याम् अर्धरात्रौ भवन्तः कुत्र गच्छन्ति अस्माकं ग्रामे त्रय जना आगताः ते विलुप्ताः तेषाम् अन्वेषणं कुर्मः एवम् एवम् प्रधाना तत्र दृष्टा तं पृच्छामः चलतु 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 दान महोदय नमस्कारः नमस्कारः कथमस्ति भवान् सम्यक् अस्मि तर्हि भवान् अत्र किं करोति मम वस्तूनि आगमिष्यन्ति तदर्थं प्रतीक्षायाम् अस्मि सम्यक् गतदिवसे ते त्रय जनाः आगतवन्तः ये भारत निर्भरस्य आत्मनिर्भरस्य कृते वार्तालापं कृतवन्तः ते प्रायः लुप्ताः दृष्टा वा न मया न दृष्टा सम्यक् यदि अग्रे कुत्रापि दृष्टिपथे आगमिष्यन्ति तर्हि सूचयतु अस्मान् आम् अवश्यम् प्रधान महोदय किं करोति भवान् यदि भवानैव एवं करिष्यति तर्हि ग्रामस्य अन्ये जनाः किं करिष्यन्ति व्यापारी अहं सर्वदा व्यापारविषये चिन्तयामि एतैः मम व्यापारस्य उपरि टिप्पणी कृता अतः अहम् एवं कृतवान् अनेन कार्यं न चलिष्यति
इदानीं सर्वेषां समक्षं क्षमायाचनां करोतु। दोषः कृतः, अतः क्षमां याचे। तस्मिन् दिने दृष्टमासीत् मया, परञ्च अहं न जानामि स्म तत्र किं चलति। एते जनाः सूचितवन्तः यत् भवन्तः स्वग्रामम् आत्मनिर्भरं कर्तुम् इच्छन्ति। मम एकः प्रश्नः अस्ति, किं भवान् कदापि स्वस्थालिकां प्रक्षालितवान्? भवत्या कदापि वस्त्रसीवनं कृतम्? भवान् कदापि सम्मार्जनीं कृतवान्? तर्हि पूर्वं स्वयमेव आत्मनिर्भराः भवन्तु।